मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णमुपभुज्यते अद्भुतरीत्या सः उपवर्णयति दिलीपः स्वपीडाम् अत्र उपवर्णयति सम्यक्तया उपवर्णयति मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया पयः पूर्वैः स्वनिश्वासैः कवोष्णम् उपभुज्यते उपभुज्यते इति क्रियापदं कर्मणि प्रयोगः किम् उपभुज्यते पयः पयः नाम तत्र जलमित्यर्थः निवापः इत्यर्थः निवापः उपभुज्यते निवापः नाम पित्रार्थं तोयं पित्रार्थम् उदकं पितृभ्यः दीयमानोदकं दीयमानः पयः इत्यर्थः एळ्ळुन्तण्णियु इत्यर्थः एळ्ळुन्तण्णियु पयः उपभुज्यते कैः पूर्वैः पूर्वैः नाम पितृभिः पितृभिः पयः उपभुज्यते कीदृशं पयः कवोष्णं पयः कवोष्णं पयः कवोष्णं नाम ल्युक्वां शीतपयः एव दीयते उष्णपयः न इति दीयते तर्पणकाले तर्पणदशायां वयम् उष्णजलेन तर्पणं न कुर्मः शीतजलेनैव तर्पणं कुर्मः परन्तु कवोष्णम् उपभुज्यते उष्णं ल्युक्वाम् अत्युष्णं नास्ति कवोष्णं नाम किञ्चित् उष्णम् ईषदुष्णम् इत्यर्थः ईषदुष्णं पयः ईषदुष्णम् उदकम् उपभुज्यते कथम् ईषदुष्णं जातं स्वनिश्वासैः पूर्वैः तेषां निश्वासैः निश्वासैः नाम उच्छ्वासनिश्वासैः इति सैन् सैन् पेरुमूचु पेरुमूचु इति वदामः किल स्वनिश्वासैः कवोष्णं जातं पयः निवापम् उपभुज्यते केन दत्तम् उदकं मया आवर्जितम् आवर्जितं नाम उपरिष्टात् अधस्ताद्यमानम् इत्यर्थः उपरिष्टात् पात्यमानम् इत्यर्थः उपरिष्टात् पात्यमानम् आवर्जितम् नूनम् अवश्यं किमर्थं पितॄणां निश्वासः जातः मत्परं दुर्लभं ते सर्वे जानन्ति मम तु पुत्रः नास्ति मम सन्तानसम्बन्धः नास्ति मत्परं कोऽपि मत्पितॄणां वंशपितॄणां निवापं दातुं कोऽपि अत्र नास्ति निवापं दातुं वा श्राद्धकर्म कर्तुं वा कोऽपि नास्ति इति कृत्वा तेषां परिदेवना इति तेषां मनः दूयते पीड्यते इत्यर्थः दूयते नाम पीड्यते इत्यर्थः स्वनिश्वासैः मत्तः परं दुर्लभं मत्वा मया आवर्जितं पयः स्वनिश्वासैः कवोष्णं जातं पूर्वैः उपभुज्यते इति अन्वयः मत्परं मदनन्तरम् अन्यारादितरते दिक् शब्द अंशु उत्तर पदाजाहि युक्ते इत्यनेन पंचमे अन्यारादितरते इति अत्र सूत्रमस्ति पंचमी कारकप्रकरणे दुर्लभं दुर्लभ्यं मत्वा मया आवर्जितम् आवर्जितं दत्तम् इत्यर्थः मद्दत्तं पयः पूर्वैः पितृभिः स्वनिश्वासैः दुःखजैः कवोष्णम् ईषदुष्णं यथा तथा उपभुज्यते यत्र कवोष्णम् ईषदुष्णं यथा तथा इति व्याख्याने उपयुज्यते तत्र अस्माभिः कवोष्णं क्रियाविशेषणम् इति अस्माभिः अवगन्तव्यम् कवोष्णं यथा तथा ईषदुष्णं यथा तथा इति यत्र व्याख्याने वयं पश्यामः यथा तथा इति पश्यामः तत्र कवोष्णम् इति अत्र उपभुज्यते इति तस्य क्रियाविशेषणं नूनमिति तर्के I wonder इत्यर्थः तर्के नाम I wonder I guess इत्यपि नूनमिति कवोष्णमिति कुशब्दस्य कवादेशः कोष्णं कवोष्णं मन्दोष्णं तदुष्णं त्रिषु तद्वति इत्यमरः इति विशेषणत्वेन एतस्य त्रिषु लिङ्गेषु ग्रहणं मत्परं दुर्लभं मत्वा नूनम् आवर्जितं मया पयः पूर्वै स्वनिश्वास
कदुष्णम् उपभुज्यते कवोष्णं कदुष्णम् इति अत्र निश्चितं मया जलं दत्तम् आद्याः पित्रादयः पितरः आत्मनिश्वासैः ईषदुष्णं पिबन्ति यतः मत्सकाशात् अन्यम् उत्तरं दुष्प्रापं ज्ञात्वा मम सन्ततिर्नास्ति मम पुत्रप्राप्तिर्नास्ति इति कृत्वा मत्परं कोऽपि निवापं दातुं न अवशिष्टः न जीवति इति यद्वा अहं परः पर्यन्तः अवधिः यस्य पयः पयसस्तत् यस्य पयसः तत् अवधिः नाम पर्यन्तं सीमा इत्यर्थः मत्परं दुर्लभं मत्वा नूनमावर्जितं मया पयः पूर्वैः श्वासैः कवोष्णमुपभुज्यते